गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् विनिःसृता। श्रीमद्भगवद्गीता महात्म्यम् अवगन्तुम् अवगमयितुं च प्रयासरताः भारतीय ज्ञानानुरक्ताः प्रियाः वीक्षकाः, वार्तावल्याः एतस्मिन् गीता ज्ञानसमन्विते अंके भवतां समेषामपि हृदा स्वागतं सत्कारं च करोमि। अयमहं गवीशद्विवेदी। ज्ञानार्जनकर्त्रीन् भारतीय ज्ञानपरम्परानुरक्तान् वार्तावली दर्शकान् अहं लता वशिष्ठः अपि अभिवादये। कार्तज्ञं च प्रकटयामि भवतः सर्वान् प्रति, यतः भवतां दर्शकानां स्नेहेन एव परिपोष्यमाणः एषः वार्तावली कार्यक्रमः निर्बाधतया प्रसार्यमाणः अस्ति। दर्शकाः, वयं प्रयत्नपूर्वकं वर्तमानकालिकानि वृत्तादीनि यत्र प्रदर्शयामः इति जानन्ति एव भवन्तः। एतस्मिन्नेव क्रमे सुभाषितमपि भवति विषयसम्बद्धम् एव। सत्यम्। एतस्मिन् श्रीमद्भगवद्गीता विषयके किं च श्रीकृष्णसम्बद्धे अङ्कविशेषे सुभाषितरूपेण प्रदर्शयामः कर्मयोगाध्यायगतम् एव श्लोकम् एतम्। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः। तू स्वभावतः प्राप्त नियत स्वरूप कर्तव्य कर्म कर, क्योंकि कर्म न करने की अपेक्षा कर्म करना श्रेष्ठ है, तथा कर्म न करने से तेरा शरीर निर्वाह भी सिद्ध नहीं होगा। You must perform your action which has been enjoined, because action is superior to inaction, and even the maintenance of your body could not be properly accomplished through inaction. कर्माचरण परम भगवदादेशम् अनुपालयन्तः वयमधुना प्रस्तुतिक्रमे देश विदेश गताः विविध वार्ताः अत्र प्रस्तुमः। इमाः चिताः वार्ताः विविध घटनाधृताः सन्ति, अथ भारतस्य स्थितिं समाजं विश्वं च प्रभावयन्ति। प्रधानमन्त्री नरेन्द्र मोदी जॉर्डन, इथियोपिया, ओमान इत्येतेषां देशानां यात्रां सम्पूरितवान्। अत्रान्तरे भारतस्य त्रिभिः देशैः व्यापकार्थिक सहभागिता सम्बद्धेषु अनेकेषु पत्रेषु हस्ताक्षराणि अपि जातानि। द्विपक्षीय स्तरीय संवादे क्षेत्रीय वैश्विक हित प्रकरणेषु चापि युगपदेव चर्चाः सञ्जाताः। यात्राकाले प्रधानमन्त्रिणे नरेन्द्र मोदिने सर्वोच्च सम्माननमपि प्रदत्तं गतम्। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याम् आयोजितं विश्व स्वास्थ्य संघटनस्य द्वितीयं वैश्विक पारम्परिक चिकित्सा शिखर सम्मेलनं सम्बोधितवान्। माई आयुष पोर्टल, आयुष मार्क इत्येतयोः पटलयोः अपि प्रधानमन्त्री प्रवर्तनं कृतवान्। संसदः उभयोः सदनयोः शीतकालिकं सत्रं सम्पन्नम्। सत्रावधौ लोकसभायां विकसित भारतजी रामजी सदृशानि 10 विधेयकानि सम्प्रस्तुतानि। तेषु एव 8 संख्याकानि विधेयकानि पारितङ्गतानि। अनेन हि साकमेव राज्यसभया अपि 8 संख्याकानि विधेयकानि पारितानि। भारतीय जनता पार्टीति दलस्य नवः राष्ट्रकार्यकार्याध्यक्षः नितिन नवीनः नवदिल्लीस्थिते दलमुख्यालये दलस्य राष्ट्रियमहासचिवैः समम् उपवेशनानि समनुष्ठितवान्। अथ विभिन्न विषयेषु विस्तृतां चर्चामपि असौ कृतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः नवदिल्ल्यां नीदरलैंड देशस्य विदेशमन्त्रिणं डेविड वैन वील इत्येतं मिलितवान्। मेलनक्रमे उभयोः नेत्रोः मिथः द्विपक्षीय सहयोगं समाश्रित्य व्यापकी चर्चा सञ्जाता। कोच्चिस्थले भारतीय नौसेना स्वदैशिकं डाइविंग सपोर्ट क्राफ्ट A-20 इत्याख्यं पोतं प्राप्तवती। सपोर्ट क्राफ्ट इत्याख्यः एषः पोतः जलाभ्यन्तरे अभियानाचरणाय सज्जितः अस्ति। दिल्लीस्थिते संस्कृत संवर्धन प्रतिष्ठाने प्रशिक्षण केन्द्र विशेषस्य उद्घाटनं राष्ट्रिय स्वयंसेवक संघस्य कार्यपरिषत् सदस्यः सुरेश सोनी वर्यः अकरोत्। संस्कृत प्रशिक्षणक्रमे अत्यन्तम् उपयोगी भवेत् एतत् केन्द्रम् इति सूच्यमानमस्ति। पञ्चस्पर्धान्वितायाः T20 श्रृङ्खलायाः अन्तिमस्पर्धायां हार्दिकतिलकयोः भद्रप्रदर्शनस्य अनन्तरं कन्दुकक्षेपकैः अपि उत्कृष्टं प्रदर्शनं कृतम्। दक्षिणाफ्रिकादलं विरुध्य तावत् 3-1 इत्याङ्कान्तरालेन भारतेन विजयः समधिगतः। स्पर्धा क्रीडकः हार्दिक पाण्ड्या इत्यसौ ख्यापितः जातः। अथ श्रृङ्खला क्रीडकत्वेन च वरुण चक्रवर्ती चितः जातः। प्रवाहि वार्तासु संस्कृतिपराः गीताधृताः च कार्यक्रमाः जाताः इति ज्ञात्वा
अत्यन्तम् उत्साहिताः स्युः भवन्तः। दर्शकानाम् उत्साहः ज्ञानं च इतोपि अभिवृद्धौ भवेताम् इत्येतदर्थं सहर्षं विज्ञापयामः यत् न केवलं देशे अपितु विदेशेषु अपि विगते मार्गशीर्षमासे श्रीमद्भगवद्गीता जयन्तीम् आलक्ष्य अनेके कार्यक्रमाः समभवन्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य। आध्यात्मिक धार्मिक तत्व चिंतन समावेशिका, शांति सद्भाव संदेश साधिका, मानव कल्याण बोधिका, समाज पथ प्रदर्शिका हि श्रीमद् भगवद्गीता भगवतः श्रीकृष्णस्य अमर संदेशैः शताब्दीभ्यः सकलमपि समाजं सविशेषं संप्रेरयति। भगवत गीता में श्री कृष्ण ने सर्वभूत हिते रताः ये बात कही है। गीता में ही कहा गया है लोक संग्रहम एवापि संपश्यन कर्तुम अहर्षि। इन दोनों ही श्लोकों का अर्थ यही है कि हम लोक कल्याण के लिए काम करें। ये हमारी नीतियों के पीछे भी भगवान श्री कृष्ण के इन्हीं श्लोकों की प्रेरणा है। श्रीमद् भगवद गीतायाः शाश्वत सार्वभौमिक संदेशान् सम्पूर्णे अपि विश्वे प्रसारयितुं मार्गशीर्षमासस्य शुक्लैकादश्यां तिथौ प्रतिवर्षं समायोज्यते अन्ताराष्ट्रियः गीता महोत्सवः। प्रवर्तमानवर्षीयः अन्ताराष्ट्रियः गीता महोत्सवः धर्मक्षेत्रं कुरुक्षेत्रं समेत्य देशस्य केरल गुजरात दिल्ली इत्यादिषु विभिन्नेषु भागेषु सोत्साहं समायोजितं गतः, यत्र लक्षशः साधकानां समवेतस्वरेण उच्चारितैः गीतापाठैः वातावरणं ज्ञानभक्तिभरितं सञ्जातम्। संस्कृत भाषा भगवद्गीता भाषा। श्रीकृष्णः गीतोपदेशं संस्कृत भाषायां कृतवान्। श्रीकृष्णः उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् इति सन्देशं दत्तवान्। श्रीमद् भगवद्गीतोपदेशः सकलमपि विश्वं जीवनसारं सन्दिशति इति सविशेषं तदा अवलोकितं गतं यदा सऊदी अरबेरान देशं समेत्य यूरोपवर्तिषु अपि अनेकेषु देशेषु ऐषमः अन्ताराष्ट्रियं गीता महोत्सवम् उपलक्ष्य विभिन्नाः कार्यक्रमाः समाचरितं गताः। श्रीमद् भगवद्गीतायाः शिक्षाः वर्तमान समये अपि जगतः लक्षशः जनान् सम्प्रेरयन्ति। अतः प्रधानमन्त्री नरेन्द्र मोदी रशिया देशस्य राष्ट्रपतये व्लादिमीर् पुतिन् इत्येतस्मै अपि रशिया भाषायाम् अनूदितां गीता ग्रन्थप्रतिं सस्नेहं सम्प्रदत्तवान्। अन्ताराष्ट्रियः गीता महोत्सवः भारतस्य शाश्वत सांस्कृतिक रिक्थगतैः जीवनसार संवलितैः समरसता संदेशैः यत्र वसुधैव कुटुम्बकम् इति भावं विस्तारयति, तत्रैव यतो धर्मस्ततो जयपरम् आचाराश्रयणमपि शिक्षयति इति विश्वाय सिद्धमस्ति नियतम् अनुकरणीयं कर्म। लता वशिष्ठकृतं वार्तावलीवृत्तं डीडी न्यूज़। शोभनं प्रेरकं च वृत्तं श्रीमद्भगवद्गीतायाः प्रचारः प्रसारः च अधिविश्वं जायमानः अस्ति इति गौरवास्पदम्। अस्माकं शीर्षनेतारः अपि तत्र सहयोगं कुर्वन्ति इत्यपि प्रशंसायोग्यम्। नूनमेव दर्शकाः ज्ञानिनः प्रायः वृद्धाः भवन्ति इति सामान्यं चिन्तनं, परं भारतीयज्ञानपरम्परायां तादृशाः अनेके आचार्याः समभवन् ये वयसा बालाः परं ज्ञानेन वृद्धाः आसन्। ऋषि परम्परान्विते एतस्मिन् भायां रते भारते धर्मध्वजधारी विलक्षणः बालः
अस्मत् सहयोगिना डॉक्टर नारायण दत्त मिश्रेण सह अस्ति संवादार्थम् उपस्थितः। नमः संस्कृतप्रियेभ्यः सर्वेभ्यः अपि दर्शकेभ्यः। अद्य वार्तावल्याः साक्षात्कारसरण्यां कश्चन विशिष्टः प्रतिभासम्पन्नः बालकः यः संस्कृतसम्भाषणे विशेषतः पटुः अस्ति सः उपस्थितः अस्ति। तस्य नाम अस्ति वृषवर्धन शर्मा इति। स्वागतमस्ति वृषवर्धन वार्तावल्यां। नमो नमः। कथमस्ति? सर्वं सम्यक्? सर्वं सम्यक् अस्ति। अस्तु, सर्वादौ अहं ज्ञातुकामः, संस्कृतविषये कथं भवान् सर्वादौ रुचिमान् जातः? मम मातापितरौ सङ्कल्पितवन्तौ यत् विद्या संस्कारेण विना अर्थहीना। अस्तु। गुरुकृपा प्रसादात् तथा भगवत्कृपा प्रसादात् मम गीतायां रुचिः उत्पन्ना। अस्तु। शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते। एतत् श्लोकः अस्ति षष्ठोऽध्यायस्य 41तमः श्लोकः। नूनम्। अस्तु, तर्हि रुचेः वर्धनं कथं नाम पितरौ कृतवन्तौ वा विशेषतः? आं, पितरौ कृतवन्तौ। ते मां श्लोकान् पाठितवन्तौ। यथा यदा अहं प्रातः उठामि, प्रातः जागरणं करोमि, तदा अहं करतलानां दर्शनं करोमि। तथा अहम् एकं श्लोकं वदामि। कः श्लोकः सः? सः श्लोकः अस्ति, कराग्रे वसते लक्ष्मी, करमध्ये सरस्वती, करमूले स्थिते गौरी, प्रभाते करदर्शनम्। सर्वाधिकं नाम रोचकं शास्त्रं किं भवदृशा? मम तु गीता एव रोचते। अनन्तरं नवमोऽध्यायस्य 27तमः श्लोकः अस्ति, यत् करोषि यदश्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम्। सम्यक्। अहं पृच्छामि, वस्तुतः तत्र 700 श्लोकाः सन्ति। नाम सर्वेषां श्लोकानां स्मरणम् अस्ति वा? आम्, सर्वेषां श्लोकानां। बहु सम्यक्। तर्हि अहं श्लोकं वदामि। कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। अग्रे किमस्ति? ऋते पित्वान् न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः। 11 द्वित्रिंशत्तमः श्लोकः अस्ति। भवान् जानाति वा, रॉबर्ट् ओपनहाइमर् इति महावैज्ञानिकः आसीत्। तं वयं फादर् आफ् एटॉमिक बॉम्ब इति नाम्ना अपि जानीमः। यदा लिटल बॉय इति एटॉमिक बॉम्ब हिरोशिमा इत्यस्य उपरि विस्फोटनं तस्य अभवत्, तदा रॉबर्ट् ओपनहाइमर् एतं श्लोकम् अवदत्, कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः, ऋते पित्वान् न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः। सम्यक्। अपरमपि श्लोकं कदाचित् सः स्मृतवान् आसीत्, दिवि सूर्यसहस्रस्य। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता, यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः। एतस्य कदा स्मरणमासीत् तस्य? यदा ट्रिनिटी टेस्ट् इति अभवत्, निर्माणक्रमे सर्वादौ निर्माणक्रमे तस्य टेस्ट् अभवत्, न्यूक्लियर् बाम्ब्, तदा सः एतं श्लोकं स्मृतवान्। एवं, बहु सम्यक्, सर्वं स्मरति भवान्। अथ विज्ञानक्षेत्रे अपि अधिका रुचिः अस्ति एवं प्रतीयते। तर्हि अन्ये के वैज्ञानिकाः ये नाम भगवद्गीतया प्रभाविताः जानाति? ऐन्स्टैन्, अल्बर्ट् ऐन्स्टैन्, तथा स्वामी विवेकानन्द। वैज्ञानिकः तु न आसीत्, किन्तु महापुरुषः। सः अपि पूर्णां भगवद्गीतां स्मृतवान् आसीत्। बहु सम्यक्। तस्य प्रियं श्लोकम् आसीत्, बुद्धियुक्तो जहातिः उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम्। सम्यक्। द्वितीयोऽध्यायस्य 50तमः श्लोकः अस्ति। तस्य अन्तिमपादं योगः कर्मसु कौशलम् इति IAS अकाडेमी, NIT गोरख्पुर, IIM कोझिकोड, IIT खड़गपुर एतेषां संस्थानां ध्येयवाक्यमपि अस्ति। सत्यं सत्यं, नाम सर्वत्र भगवद्गीतायाः प्रभावः नाम परिलक्ष्यते। एतदतिरिच्य तावत् वदतु यत् वस्तुतः
संस्कृतविषये नाम श्रीमद्भगवद्गीतायाः प्रभावः तु अस्ति एव, परन्तु भगवद्गीतां कः जानाति अधिक नाम विशेषतः कः जानाति, यः व्याकरणमपि जानाति। तर्हि भवान् संस्कृतं शुद्धं भाषते, तर्हि एतदर्थं व्याकरणं कदाचित् अधीतवान् वा? व्याकरणग्रन्थं तु न अधीतवान्, किन्तु अहम् अष्टाध्यायी जानामि। अस्तु, अष्टाध्यायी ग्रन्थं जानाति। तर्हि तत्र कति सूत्राणि सन्ति? चतुर्सहस्राणि। उपचतुर्सहस्र सूत्राणि सन्ति, सत्यं। तर्हि नाम विशिष्टं सूत्रं स्मरति? बहूनि सूत्राणि सन्ति, किन्तु तद् बहु चलति, बहु लाङ्ग् अस्ति तत्। बहु लम्बायमानानि सूत्राणि सन्ति। तर्हि एकं तद् वदामि। जानपद कुण्डगोण स्थल भाज नाग काल नील कुश कामुक कबराद् वृत्यमत्रावपना कृत्रिमा श्राणा स्थौल्य वर्णानाच्छादना योविकारक मैथुनेच्छा केशवेशेषु इति सूत्रमस्ति। बहु सम्यक्। एतस्य अर्थमपि जानाति? किमस्ति तत्र? शब्दानां परिगणनम् अस्ति न तत्र? जानपद कुण्ड गोण स्थल भाज नाग काल नील, तत्र बहूनि पदानि सन्ति। सत्यं। तर्हि एतेषां निपातनं विधीयते अथवा कथञ्चित् सिद्धिः कथं भवति एतत् निरूप्यते। भवतु, तर्हि अष्टाध्यायी ग्रन्थविषये अपि भवान् जानाति। इदानीं भगवद्गीतायाः विषये पुनरपि चर्चां कुर्मः। वस्तुतः कालोऽस्मि लोकक्षयकृत् प्रवृद्धो यत्र नाम श्लोकः अपि भवता श्रावितः सम्पूर्णः। तर्हि तत्र एवमस्ति प्रवृत्तः इति पदमस्ति। प्रवृत्तः इति पदस्य कोऽर्थः तत्र? कः प्रवृत्तः अस्ति? भगवान् लीनः तत् लोकान् समाहर्तुम् अस्मिन् काले भगवान् वदति तस्मिन् कर्मणि लीनः सः। अस्तु, सः यः स्वयं कालभूतः महाकालस्वरूपः भगवान् श्रीकृष्णः। अग्रे अपि अस्ति समाहर्तुम् इति पदमस्ति। समाहर्तुम् इत्यस्य कोऽर्थः तत्र? प्रकृतिः, प्रत्ययः, एतत् सर्वं जानाति भवान्? तत्र का प्रकृतिः अस्ति, कः प्रत्ययः? सम अनन्तरम् आद्वौ प्रत्ययौ, प्रत्ययौ उपसर्गौ वा? उपसर्गौ हर् इति धातुः, अनन्तरं तुमुन् इति प्रत्ययः अस्ति। बहु सम्यक्। तर्हि एतत् सर्वं नाम कश्चित् अध्यापकः अध्यापितवान् वा अथवा स्वयमेव ज्ञातवान्? स्वाध्यायः एव, अध्यापकः न अध्यापितवान्। एवं। तर्हि इदानीं कस्यां कक्षायां पठति भवान्? अहं चतुर्थकक्षायां पठामि। तर्हि तत्र तु नाम तत्र भिन्नरीत्या पाठनं भवति, एतत् सर्वं तु न पाठ्यते? सर्वं स्वतः एव जानाति वा? आम्, स्वतः अहं स्वाध्यायं करोमि। बहु सम्यक्। श्रीमद्भगवद्गीतायां श्लोकः अस्ति, मदनुग्रहाय परमं गुह्यमध्यात्मसंयुतम्। अग्रे किमस्ति तस्मिन् श्लोके? मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। मोहोऽयं विगतो मम। अत्र उक्तमस्ति त्वयोक्तं। त्वयोक्तं नाम कः? त्वया उक्तं, भगवता उक्तं। भगवता उक्तम्। अर्जुनः वदति त्वया उक्तं। त्वया इति कथम् उक्तं? भगवान् अस्ति श्रीकृष्णः, त्वया इति नाम सः कनिष्ठः भवति तथा एवं? अर्जुनस्य सखा एव अस्ति। यदा अर्जुनः तद् उक्तवान् तदा भगवान् विश्वरूपदर्शनं न दत्तवान्, ततः अर्जुनं न ज्ञातवान् यत् भगवान् विश्वरूपः अस्ति। अस्तु, तर्हि मैत्रीभावेन सः त्वम् इति उक्तवान्। बहुशः तत्र उक्तवान् श्रीमद्भगवद्गीतायां। किन्तु 12 तथा तस्य अनन्तरं किं त्वशब्दः इति नास्ति एव। यतः अर्जुनः तत् विश्वरूपदर्शनं कृतवान् खलु, तदानीं ज्ञातवान् एतत् एषः भगवान् अस्ति। आम् आम्। 11.41 एकादशोऽध्यायस्य 1.44 श्लोके अपि वदति, सखेति मत्वा प्रसभम्यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानन्तवेदं मया प्रमादात् प्रणयेन वापि। तस्य अर्थः सखा इति मत्वा, सः
त्वम् इत्यादि पदेन यत्किमपि त्वम् इत्यादि पदेन सम्बोधितवान् भगवान्। सः वदति हे कृष्ण, हे यादव, हे सखा इति। अजानता अहं न ज्ञातवान्, अजानता महिमानन्तवेदं मया प्रमादात् प्रणयेन वापि। प्रमादात् उक्तं वा प्रणयेन वापि वा प्रेम्णा स्नेहेन वा यदुक्तं तत्सर्वम् असङ्गतम् इति। भवान् तावत् लिपिषु तत्र एतस्य ग्रन्थस्य नाम ये श्लोकाः सन्ति तेषां समेषां लेखनमपि करोति। कथं नाम प्रेरणं जातं यत् एतस्यां लिप्यां लेखनीयं, परस्यामपि लिप्यां लेखनीयम् इति? अहं तु एकादशेषु लिपिषु लिखितवान्। ते सर्वे भारतस्य लिप्याः एव सन्ति। अतः अहं चिन्तितवान् नरेन्द्रमोदीवर्याय समर्पितुं। बहु सम्यक्। तर्हि नूनं भवदीया इच्छा पूर्णा स्यात् इति अहम् अभिलषे। भवान् एवं संस्कृतं जानाति? संस्कृतं पठति अपि? स्वपक्षतः पठति? अन्ये तु तत्र इतस्ततः गत्वा पठन्ति, विद्यालये विश्वविद्यालये गत्वा पठन्ति। तर्हि एवं रीत्या संस्कृतं ज्ञात्वा अग्रे किं कर्तुम् इच्छति? तस्य परिवर्तनं भवति। यदा अहम् एर् शो दृष्टवान् ततः मम रुचिः फैटर् पैलट् इत्यस्मिन् उत्पन्ना। इदानीम् अहं फिजिक्स्, केमिस्ट्री, बायोलजि एतेषाम् अध्ययनं करोमि। अतः मम सैन्स् मध्ये रुचिः उत्पन्ना। अतः अहं सैन्टिस्ट् भवितुम् इच्छामि भविष्ये। एवं बहु सम्यक्। किन्तु तत् संस्कृतेः आधारः एव तत्र भविष्यति। सत्यं। क्रीडाक्षेत्रेण रुचिः अस्ति? यतोहि बालाः क्रीडाक्षेत्रे तु रुचिः अस्ति एव। अहं सायङ्काले बास्केट्बाल् क्रीडितुं गच्छामि। एवं? क्रिकेट् क्रीडां न? क्रिकेट् अहं रविवारे क्रीडामि। तत्र प्रियः क्रीडकः कश्चन? विराट् कोहली आसीत्, इदानीं सः रिटैर् अभवत्। तथा सचिन् तेन्दुल्कर्, सः अपि बहु कीर्तिं तस्य बहु कीर्तिः आसीत्। कथं कीर्तिः अभवत्? अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अभ्यासेन एव डिस्ट्राक्षन् न भवेत्, फोकस् अवधानम् इति भवेत्। यदि अवधानं न स्यात् तर्हि भवान् सफलं भवितुं न अर्हति। आम्, सफलः न भवितुम् अर्हति। बहु सम्यक्। पुनरपि शुभकामनाः अग्रे तावत् वर्धताम्। भावी विद्वान्, इदानीमेव विद्वान् अस्ति भवान्, इतोपि अधिकप्रयत्नं करोतु भवान्, इतोपि तावत् संस्कृतं तत्र उन्नयतु। अस्तु, नमो नमः। धन्योऽस्मि अहम्। चेतः प्रसादकः, ज्ञानवर्धकः, प्रेरकः च संवृत्तः एषः वृषवर्धन शर्मणा सह कृतः संवादः। अभिवर्धतात् वृषवर्धनः, अभिवर्धयेच्च असौ नैजीं सनातनीं जिज्ञासाम्। श्रीमद्भगवद्गीतामये एतस्मिन् हि कार्यक्रमे सम्प्रति कालः आसन्नः संस्कृतसङ्गीतनिर्झर्याः प्रस्तुतेः। तत्र च श्रीकृष्णम् एव भजन्तः आनन्दमयाः सन्तः संस्कृतछन्दोगतान् रसान् आस्वादयामः। जोधपुरस्थस्य दिल्ली पब्लिक स्कूल इत्याख्यस्य विद्यालयस्य पक्षतः आप्तां विशेषप्रस्तुतिम् अत्र अवलोकयामः। गोविंद हरे मुरारी, हे नाथ नारायण
शोभना प्रस्तुतिः। श्रीकृष्णभावे निमग्नान् भवतः सर्वान् अपि दूरदर्शन समाचारपक्षतः विनिवेदयामः यत् एतस्मै कार्यक्रमाय सततं स्वकीयान् परामर्शान् भवन्तः प्रेषयन्तु। प्रतिक्रिया प्रेषणार्थं संकेतादीनि अत्र पट्टिकाभिः प्रदर्श्यमानानि सन्ति। सहैव जनसञ्चारमाध्यमेषु अपि टिप्पणीः लेखितुं प्रभवन्ति भवन्तः। भवतां समेषामपि परामर्शलेखनम् अस्मान् ऊर्जान्वितान् करोति। दर्शकाः, सम्प्रति इह उपस्थिता अङ्कस्य एतस्य समापनवेला। आगामिनः अङ्कस्य सज्जतायै दायित्वनिभालनार्थं च तावत् अनुज्ञापयन्तु अस्मान्। पुनरपि नूतनाङ्के आगामिनि शनिवासरे मेलिष्यामः। नमो नमः। विदग्धगोपिकामनो नमामि कुञ्जकानने प्रवृद्धवह्निपायनं किशोरकान्तिरञ्जित